कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतरां समावृतो बहुतरवस्समण्डलैः सते मनैः निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदं त्रिभुवनपावनं रजः महर्षयः पुलकदरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयति अविरलशाद्वले तले पशून्विभो भवति समं कुमारकैः अगासुरो न्यूणा भयानक सपदिशयानकाकृति महाचल प्रतिमतनो गुहा प्रसारित प्रथित मुख्य कानने मुखोदरं विहरन कौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्व तत्तनौ पशुपकुले सवस्सके विदन्निदं त्वमपि विवेशिथ प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशुपपशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्तमास्थितं महासुर प्रभव महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्तलेन नृतुरथो जगुः सुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतः तदनुगतः कुमारकैः दिने पुनः तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवं कामपि मुरलीं नितम्बके निवेशयन् कवलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान भुभोजिखिदशगणैर्मुदा नुतः सुखाशनं तु इह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतः त्रिदशवरेर्जगत्पते मरुत्पुरीनिलयगदात् प्रपाहि मां नारायण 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 ായണ നാരായണ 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 കൃഷർപ്പപ്പണമസ്തു